नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं जरदासि त्वमेव केवलं धरदासि त्वमेव केवलं हरदासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतमवच्मि सत्यमवच्मि अवत्वम् अहम् अवक्तारं नवश्रोतारं नवधातारं नवधातारं अवादो वचावनमजिषम् अवश्याद आद अवभ्रस्ताद अवोत्तराद अवचूर्ध्वाद अवाधराद सर्वतो मां पाहि पाहि समन्ताद मम वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं दयं तत्तो जायते सर्वं दयं तत्त्वस्तिष्ठति सर्वं दयं दैलेमेष्यति सर्वं दयं दै प्रध्येति त्वं भूमिरापो नलो निलो नभाः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीताः त्वं देहत्रयातीताः त्वमवस्थात्रयातीताः त्वं कालत्रयातीताः त्वं मूलाधारोऽसिदोऽसि नित्यं त्वां शक्तित्रयात्मकाः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरमनुस्वारः परतरः अर्धेन्दूलसीधम् गार्हेण रुद्धम् एतत्तमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरूतरूपम् नादः सन्धानां सहितासन्धेः तैषा गणेशविद्या गणगुरुषेः नीषद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमो नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवं कुशधारिणं रथं च वरदं हस्ते बिभ्राशाढमूषकध्वजं रक्तं लम्बोदरं शूलपकर्णकं रक्तवासं रक्तगन्धादलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कर्णमच्युतम् आविर्भूतद्रष्ट्याद्यो प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति नित्यं स योगी योगिनम्राः नमो राधपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः नमस्कारं कुर्यात् नमस्कुर्वोऽहम् अथ श्री स्वामी समर्थ प्रेरणायाम श्री स्वामी समर्थ प्रीत्यर्थम पंचामृतं स्नानं समर्पयामि तदनन्तरेण दुग्धोदकं स्नानीयं समर्पयामि अथ श्री दुग्धोदकं स्नानान्तरेण पुनरपि श्री शुद्धोदकं स्नानीयं समर्पयामि नमस्कारं कुर्यात् नमस्करोमि अवधूत चिंतन श्री गुरुदेव दत्त सद्गुरु श्री स्वामी समर्थ महाराज की जय।